अथातो वमनविरेचनविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। कफे विदध्याद्वमनं, कफे विदध्याद्वमनं संयोगे वा कफोल्बणे, संयोगे वा कफोल्बणे तद्वद्विरेचनं पित्ते, तद्वद्विरेचनं पित्ते विशेषेण तु वामयेत्, विशेषेण तु वामयेत्। कफे विदध्याद्वमनं संयोगे वा कफोल्बणे, कफे विदध्याद्वमनं संयोगे वा कफोल्बणे तद्वद्विरेचनं पित्ते विशेषेण तु वामयेत्, तद्वद्विरेचनं पित्ते विशेषेण तु वामयेत्। कफे विदध्याद्वमनं संयोगे वा कफोल्बणे तद्वद्विरेचनं पित्ते विशेषेण तु वामयेत्। कफे विदध्याद्वमनं संयोगे वा कफोल्बणे तद्वद्विरेचनं पित्ते विशेषेण तु वामयेत्। नवज्वरातिसाराधः, नवज्वरातिसाराधः पित्तासृग्राजयक्ष्मिणः, पित्तासृग्राजयक्ष्मिणः कुष्ठमेहापचीग्रन्थि, कुष्ठमेहापचीग्रन्थि श्लीपदोन्मादकासिनः, श्लीपदोन्मादकासिनः। नवज्वरातिसाराधः पित्तासृग्राजयक्ष्मिणः, नवज्वरातिसाराधः पित्तासृग्राजयक्ष्मिणः कुष्ठमेहापचीग्रन्थिश्लीपदोन्मादकासिनः, कुष्ठमेहापचीग्रन्थिश्लीपदोन्मादकासिनः। नवज्वरातिसाराधः पित्तासृग्राजयक्ष्मिणः कुष्ठमेहापचीग्रन्थिश्लीपदोन्मादकासिनः। नवज्वरातिसाराधः पित्तासृग्राजयक्ष्मिणः कुष्ठमेहापचीग्रन्थिश्लीपदोन्मादकासिनः। श्वासहृल्लासवीसर्प, श्वासहृल्लासवीसर्प स्तन्यदोषोर्ध्वरोगिणः, स्तन्यदोषोर्ध्वरोगिणः। श्वासहृल्लासवीसर्पस्तन्यदोषोर्ध्वरोगिणः, श्वासहृल्लासवीसर्पस्तन्यदोषोर्ध्वरोगिणः। अवाम्या गर्भिणीरूक्षः, अवाम्या गर्भिणीरूक्षः क्षुधितो नित्यदुःखितः, क्षुधितो नित्यदुःखितः। बालवृद्धकृशस्थूल, बालवृद्धकृशस्थूल हृद्रोगिक्षतदुर्बलाः, हृद्रोगिक्षतदुर्बलाः। अवाम्या गर्भिणीरूक्षः क्षुधितो नित्यदुःखितः, अवाम्या गर्भिणीरूक्षः क्षुधितो नित्यदुःखितः। बालवृद्धकृशस्थूलहृद्रोगिक्षतदुर्बलाः, बालवृद्धकृशस्थूलहृद्रोगिक्षतदुर्बलाः। अवाम्या गर्भिणीरूक्षः क्षुधितो नित्यदुःखितः, बालवृद्धकृशस्थूलहृद्रोगिक्षतदुर्बलाः। अवाम्या गर्भिणीरूक्षः क्षुधितो नित्यदुःखितः, बालवृद्धकृशस्थूलहृद्रोगिक्षतदुर्बलाः। प्रसक्तवमथुप्लीह, प्रसक्तवमथुप्लीह तिमिरक्रिमिकोष्ठिनः, तिमिरक्रिमिकोष्ठिनः। ऊर्ध्वप्रवृत्तवायवस्र, ऊर्ध्वप्रवृत्तवायवस्र दत्तबस्तिहतस्वराः, दत्तबस्तिहतस्वराः। प्रसक्तवमथुप्लीह तिमिरक्रिमिकोष्ठिनः, प्रसक्तवमथुप्लीह तिमिरक्रिमिकोष्ठिनः। ऊर्ध्वप्रवृत्तवायवस्र दत्तबस्तिहतस्वराः, ऊर्ध्वप्रवृत्तवायवस्र दत्तबस्तिहतस्वराः। प्रसक्तवमथुप्लीह तिमिरक्रिमिकोष्ठिनः, ऊर्ध्वप्रवृत्तवायवस्र दत्तबस्तिहतस्वराः। प्रसक्तवमथुप्लीह तिमिरक्रिमिकोष्ठिनः, ऊर्ध्वप्रवृत्तवाय्वस्रदत्तबस्तिहतस्वराः। मूत्राघात्युदरी गुल्मी। मूत्राघात्युदरी गुल्मी। दुर्वमोत्यग्निरर्शसः। दुर्वमोत्यग्निरर्शसः। उदावर्तभ्रमाष्ठीला। उदावर्तभ्रमाष्ठीला। पार्श्वरुग्वातरोगिणः। पार्श्वरुग्वातरोगिणः। मूत्राघात्युदरी गुल्मी दुर्वमोत्यग्निरर्शसः। मूत्राघात्युदरी गुल्मी दुर्वमोत्यग्निरर्शसः। उदावर्तभ्रमाष्ठीला पार्श्वरुग्वातरोगिणः। उदावर्तभ्रमाष्ठीला पार्श्वरुग्वातरोगिणः। मूत्राघात्युदरी गुल्मी दुर्वमोत्यग्निरर्शसः। उदावर्तभ्रमाष्ठीला पार्श्वरुग्वातरोगिणः। मूत्राघात्युदरी गुल्मी दुर्वमोत्यग्निरर्शसः। उदावर्तभ्रमाष्ठीला पार्श्वरुग्वातरोगिणः। ऋते विषगराजीर्ण। ऋते विषगराजीर्ण। विरुद्धाभ्यवहारतः। विरुद्धाभ्यवहारतः। प्रसक्तवमथोः पूर्वे। प्रसक्तवमथोः पूर्वे। प्रायेणामज्वरोऽपि च। प्रायेणामज्वरोऽपि च। ऋते विषगराजीर्णविरुद्धाभ्यवहारतः। ऋते विषगराजीर्णविरुद्धाभ्यवहारतः। प्रसक्तवमथोः पूर्वे प्रायेणामज्वरोऽपि च। प्रसक्तवमथोः पूर्वे प्रायेणामज्वरोऽपि च। ऋते विषगराजीर्णविरुद्धाभ्यवहारतः। प्रसक्तवमथोः पूर्वे प्रायेणामज्वरोऽपि च। ऋते विषगराजीर्णविरुद्धाभ्यवहारतः। प्रसक्तवमथोः पूर्वे प्रायेणामज्वरोऽपि च। धूमान्तैः कर्मभिर्वर्ज्याः। धूमान्तैः कर्मभिर्वर्ज्याः। सर्वैरेव त्वजीर्णिनः। सर्वैरेव त्वजीर्णिनः। धूमान्तैः कर्मभिर्वर्ज्याः सर्वैरेव त्वजीर्णिनः। धूमान्तैः कर्मभिर्वर्ज्याः सर्वैरेव त्वजीर्णिनः। विरेकसाध्या गुल्मार्शो। विरेकसाध्या गुल्मार्शो। विस्फोटव्यङ्गकामलाः। विस्फोटव्यङ्गकामलाः। जीर्णज्वरोदरगर। जीर्णज्वरोदरगर। छर्दिप्लीहहलीमकाः। छर्दिप्लीहहलीमकाः। विरेकसाध्या गुल्मार्शो विस्फोटव्यङ्गकामलाः। विरेकसाध्या गुल्मार्शो विस्फोटव्यङ्गकामलाः। जीर्णज्वरोदरगरच्छर्दिप्लीहहलीमकाः। जीर्णज्वरोदरगरच्छर्दिप्लीहहलीमकाः। विरेकसाध्या गुल्मार्शो विस्फोटव्यङ्गकामलाः। जीर्णज्वरोदरगरच्छर्दिप्लीहहलीमकाः। विरेकसाध्या गुल्मार्शो विस्फोटव्यङ्गकामलाः। जीर्णज्वरोदरगरच्छर्दिप्लीहहलीमकाः। विद्रधिस्तिमिरं काचः। विद्रधिस्तिमिरं काचः। स्यन्दः पक्वाशयव्यथा। स्यन्दः पक्वाशयव्यथा। योनिशुक्राश्रया रोगाः। योनिशुक्राश्रया रोगाः। कोष्ठगाः क्रमयो व्रणाः। कोष्ठगाः क्रमयो व्रणाः। विद्रधिस्तिमिरं काचस्यन्दः पक्वाशयव्यथा। विद्रधिस्तिमिरं काचस्यन्दः पक्वाशयव्यथा। योनिशुक्राश्रया रोगाः कोष्ठगाः क्रमयो व्रणाः। योनिशुक्राश्रया रोगाः कोष्ठगाः क्रमयो व्रणाः। विद्रधिस्तिमिरं काचस्यन्दः पक्वाशयव्यथा। योनिशुक्राश्रया रोगाः कोष्ठगाः कृमयो व्रणाः। विद्रधिस्तिमिरं काचस्यन्दः पक्वाशयव्यथा। योनिशुक्राश्रया रोगाः कोष्ठगाः कृमयो व्रणाः। वातास्रमूर्ध्वगं रक्तं। वातास्रमूर्ध्वगं रक्तं। मूत्राघातस्य कृद्ग्रहः। मूत्राघातस्य कृद्ग्रहः। वाम्याश्च कुष्ठमेहाद्याः। वाम्याश्च कुष्ठमेहाद्याः। न तु रेच्या नवज्वरी। न तु रेच्या नवज्वरी। वातास्रमूर्ध्वगं रक्तं मूत्राघातस्य कृद्ग्रहः। वातास्रमूर्ध्वगं रक्तं मूत्राघातस्य कृद्ग्रहः। वाम्याश्च कुष्ठमेहाद्या न तु रेच्या नवज्वरी। वाम्याश्च कुष्ठमेहाद्या न तु रेच्या नवज्वरी। वातास्रमूर्ध्वगं रक्तं मूत्राघातस्य कृद्ग्रहः। वाम्याश्च कुष्ठमेहाद्या न तु रेच्या नवज्वरी। वातास्रमूर्ध्वगं रक्तं मूत्राघातस्य कृद्ग्रहः। वाम्याश्च कुष्ठमेहाद्या न तु रेच्या नवज्वरी। अल्पाग्न्यधोगपित्तास्र। अल्पाग्न्यधोगपित्तास्र। शतपाय्वतिसारिणः। शतपाय्वतिसारिणः। सशल्यास्थापितक्रूर। सशल्यास्थापितक्रूर। कोष्ठातिस्निग्धशोषिणः। कोष्ठातिस्निग्धशोषिणः। अल्पाग्न्यधोगपित्तास्रक्षतपाय्वतिसारिणः। अल्पाग्न्यधोगपित्तास्रक्षतपाय्वतिसारिणः। सशल्यास्थापितक्रूरकोष्ठातिस्निग्धशोषिणः। सशल्यास्थापितक्रूरकोष्ठातिस्निग्धशोषिणः। अल्पाग्न्यधोगपित्तास्रक्षतपाय्वतिसारिणः। सशल्यास्थापितक्रूरकोष्ठातिस्निग्धशोषिणः। अल्पाग्न्यधोगपित्तास्रक्षतपाय्वतिसारिणः। सशल्यास्थापितक्रूरकोष्ठातिस्निग्धशोषिणः। अथ साधारणे काले। अथ साधारणे काले। स्निग्धस्विन्नं यथाविधि। स्निग्धस्विन्नं यथाविधि। श्वोवम्यमुत्क्लिष्टकफं। श्वोवम्यमुत्क्लिष्टकफं। मत्स्यमाशतिलादिभिः। मत्स्यमाशतिलादिभिः। अथ साधारणे काले स्निग्धस्विन्नं यथाविधि। अथ साधारणे काले स्निग्धस्विन्नं यथाविधि। श्वोवम्यमुत्क्लिष्टकफं मत्स्यमाशतिलादिभिः। श्वोवम्यमुत्क्लिष्टकफं मत्स्यमाशतिलादिभिः। अथ साधारणे काले स्निग्धस्विन्नं यथाविधि। श्वोवम्यमुत्क्लिष्टकफं मत्स्यमाशतिलादिभिः। अथ साधारणे काले स्निग्धस्विन्नं यथाविधि। श्वोवम्यमुत्क्लिष्टकफं मत्स्यमाशतिलादिभिः। निशां सुप्तं सुजीर्णान्नं। निशां सुप्तं सुजीर्णान्नं। पूर्वाह्णे कृतमङ्गलम्। पूर्वाह्णे कृतमङ्गलम्। निरन्नमीषत् स्निग्धं वा। निरन्नमीषत् स्निग्धं वा। पेयया पीतसर्पिषम्। पेयया पीतसर्पिषम्। निशां सुप्तं सुजीर्णान्नं पूर्वाह्णे कृतमङ्गलम्। निशां सुप्तं सुजीर्णान्नं पूर्वाह्णे कृतमङ्गलम्। निरन्नमीषत् स्निग्धं वा पेयया पीतसर्पिषम्। निरन्नमीषत् स्निग्धं वा पेयया पीतसर्पिषम्। निशां सुप्तं सुजीर्णान्नं पूर्वाह्णे कृतमङ्गलम्। निरन्नमीषत् स्निग्धं वा पेयया पीतसर्पिषम्। निशां सुप्तं सुजीर्णान्नं पूर्वाह्णे कृतमङ्गलम्। निरन्नमीषत् स्निग्धं वा पेयया पीतसर्पिषम्। वृद्धबालाबलक्लीब। वृद्धबालाबलक्लीब। भीरून् रोगानुरोधतः। भीरून् रोगानुरोधतः। आकण्ठं पायितान्मद्यम्। आकण्ठं पायितान्मद्यम्। क्षीरमिक्षुरसंरसम्। क्षीरमिक्षुरसंरसम्। वृद्धबालाबलक्लीबभीरून् रोगानुरोधतः। वृद्धबालाबलक्लीबभीरून् रोगानुरोधतः। आकण्ठं पायितान्मद्यं क्षीरमिक्षुरसंरसम्। आकण्ठं पायितान्मद्यं क्षीरमिक्षुरसंरसम्। वृद्धबालाबलक्लीबभीरून् रोगानुरोधतः। आकण्ठं पायितान्मद्यं क्षीरमिक्षुरसंरसम्। वृद्धबालाबलक्लीबभीरून् रोगानुरोधतः। आकण्ठं पायितान्मद्यं क्षीरमिक्षुरसंरसम्। यथा विकारविहितां। यथा विकारविहितां। मधुसैन्धवसंयुतां। मधुसैन्धवसंयुतां। कोष्ठं विभज्य भैषज्य। कोष्ठं विभज्य भैषज्य। मात्रां मन्त्राभिमन्त्रितां। मात्रां मन्त्राभिमन्त्रितां। यथा विकारविहितां मधुसैन्धवसंयुतां। यथा विकारविहितां मधुसैन्धवसंयुतां। कोष्ठं विभज्य भैषज्य मात्रां मन्त्राभिमन्त्रितां। कोष्ठं विभज्य भैषज्य मात्रां मन्त्राभिमन्त्रितां। यथा विकारविहितां मधुसैन्धवसंयुतां। कोष्ठं विभज्य भैषज्य मात्रां मन्त्राभिमन्त्रितां। यथा विकारविहितां मधुसैन्धवसंयुतां। कोष्ठं विभज्य भैषज्य मात्रां मन्त्राभिमन्त्रितां। ब्रह्मदक्षाश्विरुद्रेन्द्र। ब्रह्मदक्षाश्विरुद्रेन्द्र। भूचन्द्रार्कानिलानलाः। भूचन्द्रार्कानिलानलाः। ऋषयः सौषधिग्रामाः। ऋषयः सौषधिग्रामाः। भूतसङ्घाश्च पान्तु वः। भूतसङ्घाश्च पान्तु वः। ब्रह्मदक्षाश्विरुद्रेन्द्र भूचन्द्रार्कानिलानलाः। ब्रह्मदक्षाश्विरुद्रेन्द्र भूचन्द्रार्कानिलानलाः। ऋषयः सौषधिग्रामा भूतसङ्घाश्च पान्तु वः। ऋषयः सौषधिग्रामा भूतसङ्घाश्च पान्तु वः। ब्रह्मदक्षाश्विरुद्रेन्द्र भूचन्द्रार्कानिलानलाः। ऋषयः सौषधिग्रामा भूतसङ्घाश्च पान्तु वः। ब्रह्मदक्षाश्विरुद्रेन्द्र भूचन्द्रार्कानिलानलाः। ऋषयः सौषधिग्रामा भूतसङ्घाश्च पान्तु वः। रसायनमिव ऋषीणां। रसायनमिव ऋषीणां। अमराणामिवामृतम्। अमराणामिवामृतम्। सुधेवोत्तमनागानां। सुधेवोत्तमनागानां। भैषज्यमिदमस्तु ते। भैषज्यमिदमस्तु ते। रसायनमिव ऋषीणाममराणामिवामृतम्। रसायनमिव ऋषीणाममराणामिवामृतम्। सुधेवोत्तमनागानां भैषज्यमिदमस्तु ते। सुधेवोत्तमनागानां भैषज्यमिदमस्तु ते। रसायनमिव ऋषीणाममराणामिवामृतम्। सुधेवोत्तमनागानां भैषज्यमिदमस्तु ते। रसायनमिव ऋषीणाममराणामिवामृतम्। सुधेवोत्तमनागानां भैषज्यमिदमस्तु ते। ॐ नमो भगवते भैषज्यगुरवे वैडूर्यप्रभराजाय तथागतायार्हते सम्यक् सम्बुद्धाय। तद्यथा। ॐ भैषज्ये भैषज्ये महाभैषज्ये समुद्गते स्वाहा। प्राङ्मुखं पाययेत्पीतः। प्राङ्मुखं पाययेत्पीतः। मुहूर्तमनुपालयेत्। मुहूर्तमनुपालयेत्। तन्मना जातहृल्लास। तन्मना जातहृल्लास। प्रसेकश्छर्दयेत्ततः। प्रसेकश्छर्दयेत्ततः। प्राङ्मुखं पाययेत्पीतो मुहूर्तमनुपालयेत्। प्राङ्मुखं पाययेत्पीतो मुहूर्तमनुपालयेत्। तन्मना जातहृल्लास प्रसेकश्छर्दयेत्ततः। तन्मना जातहृल्लास प्रसेकश्छर्दयेत्ततः। प्राङ्मुखं पाययेत्पीतो मुहूर्तमनुपालयेत्। तन्मना जातहृल्लास प्रसेकश्छर्दयेत्ततः। प्राङ्मुखं पाययेत्पीतो मुहूर्तमनुपालयेत्। तन्मना जातहृल्लास प्रसेकश्छर्दयेत्ततः। अङ्गुलिभ्यामनायस्तः। अङ्गुलिभ्यामनायस्तः। नालेन मृदुनाथवा। नालेन मृदुनाथवा। गलताल्वरुजन्वेगान्। गलताल्वरुजन्वेगान्। अप्रवृत्तान् प्रवर्तयन्। अप्रवृत्तान् प्रवर्तयन्। अङ्गुलिभ्यामनायस्तो नालेन मृदुनाथवा। अङ्गुलिभ्यामनायस्तो नालेन मृदुनाथवा। गलताल्वरुजन्वेगानप्रवृत्तान् प्रवर्तयन्। गलताल्वरुजन्वेगानप्रवृत्तान् प्रवर्तयन्। अङ्गुलिभ्यामनायस्तो नालेन मृदुनाथवा। गलताल्वरुजन्वेगानप्रवृत्तान् प्रवर्तयन्। अङ्गुलिभ्यामनायस्तो नालेन मृदुनाथवा। गलताल्वरुजन्वेगानप्रवृत्तान् प्रवर्तयन्। प्रवर्तयन् प्रवृत्तांश्च। प्रवर्तयन् प्रवृत्तांश्च। जानुतुल्यासने स्थितः। जानुतुल्यासने स्थितः। उभे पार्श्वे ललाटं च। उभे पार्श्वे ललाटं च। वमतश्चास्य धारयेत्। वमतश्चास्य धारयेत्। प्रवर्तयन् प्रवृत्तांश्च जानुतुल्यासने स्थितः। प्रवर्तयन् प्रवृत्तांश्च जानुतुल्यासने स्थितः। उभे पार्श्वे ललाटं च वमतश्चास्य धारयेत्। उभे पार्श्वे ललाटं च वमतश्चास्य धारयेत्। प्रवर्तयन् प्रवृत्तांश्च जानुतुल्यासने स्थितः। उभे पार्श्वे ललाटं च वमतश्चास्य धारयेत्। प्रवर्तयन् प्रवृत्तांश्च जानुतुल्यासने स्थितः। उभे पार्श्वे ललाटं च वमतश्चास्य धारयेत्। प्रपीडयेत् तथा नाभिं। प्रपीडयेत् तथा नाभिं। पृष्ठं च प्रतिलोमतः। पृष्ठं च प्रतिलोमतः। प्रपीडयेत् तथा नाभिं पृष्ठं च प्रतिलोमतः। प्रपीडयेत् तथा नाभिं पृष्ठं च प्रतिलोमतः। कफे तीक्ष्णोष्णकटुकैः। कफे तीक्ष्णोष्णकटुकैः। पित्ते स्वादुहिमैरिति। पित्ते स्वादुहिमैरिति। वमेत् स्निग्धाम्ललवणैः। वमेत् स्निग्धाम्ललवणैः। संसृष्टे मरुता कफे। संसृष्टे मरुता कफे। कफे तीक्ष्णोष्णकटुकैः पित्ते स्वादुहिमैरिति। कफे तीक्ष्णोष्णकटुकैः पित्ते स्वादुहिमैरिति। वमेत् स्निग्धाम्ललवणैः संसृष्टे मरुता कफे। वमेत् स्निग्धाम्ललवणैः संसृष्टे मरुता कफे। कफे तीक्ष्णोष्णकटुकैः पित्ते स्वादुहिमैरिति। वमेत् स्निग्धाम्ललवणैः संसृष्टे मरुता कफे। कफे तीक्ष्णोष्णकटुकैः पित्ते स्वादुहिमैरिति। वमेत् स्निग्धाम्ललवणैः संसृष्टे मरुता कफे। पित्तस्य दर्शनं यावत्। पित्तस्य दर्शनं यावत्। छेदो वा श्लेष्मणो भवेत्। छेदो वा श्लेष्मणो भवेत्। पित्तस्य दर्शनं यावत् छेदो वा श्लेष्मणो भवेत्। पित्तस्य दर्शनं यावत् छेदो वा श्लेष्मणो भवेत्। हीनवेगः कणाधात्री। हीनवेगः कणाधात्री। सिद्धार्थलवणोदकैः। सिद्धार्थलवणोदकैः। वमेत् पुनः पुनस्तत्र। वमेत् पुनः पुनस्तत्र। वेगानामप्रवर्तनम्। वेगानामप्रवर्तनम्। हीनवेगः कणाधात्री सिद्धार्थलवणोदकैः। हीनवेगः कणाधात्री सिद्धार्थलवणोदकैः। वमेत् पुनः पुनस्तत्र वेगानामप्रवर्तनम्। वमेत् पुनः पुनस्तत्र वेगानामप्रवर्तनम्। हीनवेगः कणाधात्री सिद्धार्थलवणोदकैः। वमेत् पुनः पुनस्तत्र वेगानामप्रवर्तनम्। हीनवेगः कणाधात्री सिद्धार्थलवणोदकैः। वमेत् पुनः पुनस्तत्र वेगानामप्रवर्तनम्। प्रवृत्तिः सविबन्धा वा। प्रवृत्तिः सविबन्धा वा। केवलस्यौषधस्य वा। केवलस्यौषधस्य वा। अयोगस्तेन निष्ठीव। अयोगस्तेन निष्ठीव। कण्डूकोठज्वरादयः। कण्डूकोठज्वरादयः। प्रवृत्तिः सविबन्धा वा केवलस्यौषधस्य वा। प्रवृत्तिः सविबन्धा वा केवलस्यौषधस्य वा। अयोगस्तेन निष्ठीव कण्डूकोठज्वरादयः। अयोगस्तेन निष्ठीव कण्डूकोठज्वरादयः। प्रवृत्तिः सविबन्धा वा केवलस्यौषधस्य वा। अयोगस्तेन निष्ठीव कण्डूकोठज्वरादयः। प्रवृत्तिः सविबन्धा वा केवलस्यौषधस्य वा। अयोगस्तेन निष्ठीव कण्डूकोठज्वरादयः। निर्विबन्धं प्रवर्तन्ते। निर्विबन्धं प्रवर्तन्ते। कफपित्तानिलाः क्रमात्। कफपित्तानिलाः क्रमात्। मनः प्रसादस्वास्थ्यं च। मनः प्रसादस्वास्थ्यं च। अवस्थानं च स्वयं भवेत्। अवस्थानं च स्वयं भवेत्। निर्विबन्धं प्रवर्तन्ते कफपित्तानिलाः क्रमात्। निर्विबन्धं प्रवर्तन्ते कफपित्तानिलाः क्रमात्। मनः प्रसादस्वास्थ्यं चावस्थानं च स्वयं भवेत्। मनः प्रसादस्वास्थ्यं चावस्थानं च स्वयं भवेत्। निर्विबन्धं प्रवर्तन्ते कफपित्तानिलाः क्रमात्। मनः प्रसादस्वास्थ्यं चावस्थानं च स्वयं भवेत्। निर्विबन्धं प्रवर्तन्ते कफपित्तानिलाः क्रमात्। मनः प्रसादस्वास्थ्यं चावस्थानं च स्वयं भवेत्। वैपरीत्यमयोगानां। वैपरीत्यमयोगानां। न चातिमहती व्यथा। न चातिमहती व्यथा। सम्यग्योगेति योगे तु। सम्यग्योगेति योगे तु। हेन चन्द्रकरक्तवत्। हेन चन्द्रकरक्तवत्। वैपरीत्यमयोगानां न चातिमहती व्यथा। वैपरीत्यमयोगानां न चातिमहती व्यथा। सम्यग्योगेति योगे तु फेन चन्द्रकरक्तवत्। सम्यग्योगेति योगे तु फेन चन्द्रकरक्तवत्। वैपरीत्यमयोगानां न चातिमहती व्यथा। सम्यग्योगेति योगे तु फेन चन्द्रकरक्तवत्। वैपरीत्यमयोगानां न चातिमहती व्यथा। सम्यग्योगेति योगे तु फेन चन्द्रकरक्तवत्। वमितं क्षामतादाहः। वमितं क्षामतादाहः। कण्ठशोषस्तमो भ्रमः। कण्ठशोषस्तमो भ्रमः। घोरा वाय्वामया मृत्युः। घोरा वाय्वामया मृत्युः। जीवशोणितनिर्गमात्। जीवशोणितनिर्गमात्। वमितं क्षामतादाहः कण्ठशोषस्तमो भ्रमः। वमितं क्षामतादाहः कण्ठशोषस्तमो भ्रमः। घोरा वाय्वामया मृत्युर्जीवशोणितनिर्गमात्। घोरा वाय्वामया मृत्युर्जीवशोणितनिर्गमात्। वमितं क्षामतादाहः कण्ठशोषस्तमो भ्रमः। घोरा वाय्वामया मृत्युर्जीवशोणितनिर्गमात्। वमितं क्षामतादाहः कण्ठशोषस्तमो भ्रमः। घोरा वाय्वामया मृत्युर्जीवशोणितनिर्गमात्। सम्यग्योगेन वमितं। सम्यग्योगेन वमितं। क्षणमाश्वास्य पाययेत्। क्षणमाश्वास्य पाययेत्। धूमत्रयस्यान्यतमं। धूमत्रयस्यान्यतमं। स्नेहाचारमथादिशेत्। स्नेहाचारमथादिशेत्। सम्यग्योगेन वमितं क्षणमाश्वास्य पाययेत्। सम्यग्योगेन वमितं क्षणमाश्वास्य पाययेत्। धूमत्रयस्यान्यतमं स्नेहाचारमथादिशेत्। धूमत्रयस्यान्यतमं स्नेहाचारमथादिशेत्। सम्यग्योगेन वमितं क्षणमाश्वास्य पाययेत्। धूमत्रयस्यान्यतमं स्नेहाचारमथादिशेत्। सम्यग्योगेन वमितं क्षणमाश्वास्य पाययेत्। धूमत्रयस्यान्यतमं स्नेहाचारमथादिशेत्। ततः सायं प्रभाते वा। ततः सायं प्रभाते वा। क्षुद्वान् स्नातः सुखाम्बुना। क्षुद्वान् स्नातः सुखाम्बुना। भुञ्जानो रक्तशाल्यन्नं। भुञ्जानो रक्तशाल्यन्नं। भजेत्पेयादिकं क्रमम्। भजेत्पेयादिकं क्रमम्। ततः सायं प्रभाते वा। क्षुद्वान् स्नातः सुखाम्बुना। ततः सायं प्रभाते वा। क्षुद्वान् स्नातः सुखाम्बुना। भुञ्जानो रक्तशाल्यन्नं भजेत्पेयादिकं क्रमम्। भुञ्जानो रक्तशाल्यन्नं भजेत्पेयादिकं क्रमम्। ततः सायं प्रभाते वा। क्षुद्वान् स्नातः सुखाम्बुना। भुञ्जानो रक्तशाल्यन्नं भजेत्पेयादिकं क्रमम्। ततः सायं प्रभाते वा। क्षुद्वान् स्नातः सुखाम्बुना। भुञ्जानो रक्तशाल्यन्नं भजेत्पेयादिकं क्रमम्। पेयां विलेपीमकृतं कृतं च। पेयां विलेपीमकृतं कृतं च। यूषं रसं त्रीनुभयं तथैकम्। यूषं रसं त्रीनुभयं तथैकम्। क्रमेण सेवेत नरोन्नकालान्। क्रमेण सेवेत नरोन्नकालान्। प्रधानमध्यावरशुद्धिशुद्धः। प्रधानमध्यावरशुद्धिशुद्धः। पेयां विलेपीमकृतं कृतं च। यूषं रसं त्रीनुभयं तथैकम्। पेयां विलेपीमकृतं कृतं च। यूषं रसं त्रीनुभयं तथैकम्। क्रमेण सेवेत नरोन्नकालान्। प्रधानमध्यावरशुद्धिशुद्धः। क्रमेण सेवेत नरोन्नकालान्। प्रधानमध्यावरशुद्धिशुद्धः। पेयां विलेपीमकृतं कृतं च। यूषं रसं त्रीनुभयं तथैकम्। क्रमेण सेवेत नरोन्नकालान्। प्रधानमध्यावरशुद्धिशुद्धः। पेयां विलेपीमकृतं कृतं च। यूषं रसं त्रीनुभयं तथैकम्। क्रमेण सेवेत नरोन्नकालान्। प्रधानमध्यावरशुद्धिशुद्धः। यथाणुरग्निस्तृणगोमयाद्यैः। यथाणुरग्निस्तृणगोमयाद्यैः। सन्धुक्ष्यमाणो भवति क्रमेण। सन्धुक्ष्यमाणो भवति क्रमेण। महान् स्थिरः सर्वपचस्तथैव। महान् स्थिरः सर्वपचस्तथैव। शुद्धस्य पेयादिभिरन्तराग्निः। शुद्धस्य पेयादिभिरन्तराग्निः। यथाणुरग्निस्तृणगोमयाद्यैः सन्धुक्ष्यमाणो भवति क्रमेण। यथाणुरग्निस्तृणगोमयाद्यैः सन्धुक्ष्यमाणो भवति क्रमेण। महान् स्थिरः सर्वपचस्तथैव शुद्धस्य पेयादिभिरन्तराग्निः। महान् स्थिरः सर्वपचस्तथैव शुद्धस्य पेयादिभिरन्तराग्निः। यथाणुरग्निस्तृणगोमयाद्यैः सन्धुक्ष्यमाणो भवति क्रमेण। महान् स्थिरः सर्वपचस्तथैव शुद्धस्य पेयादिभिरन्तराग्निः। यथाणुरग्निस्तृणगोमयाद्यैः सन्धुक्ष्यमाणो भवति क्रमेण। महान् स्थिरः सर्वपचस्तथैव शुद्धस्य पेयादिभिरन्तराग्निः। जघन्यमध्यप्रवरे तु वेगाः। जघन्यमध्यप्रवरे तु वेगाः। चत्वार इष्टावमने षडष्टौ। चत्वार इष्टावमने षडष्टौ। दशैव ते द्वित्रिगुणा विरेके। दशैव ते द्वित्रिगुणा विरेके। प्रस्थस्तथा स्याद्विचतुर्गुणश्च। प्रस्थस्तथा स्याद्विचतुर्गुणश्च। जघन्यमध्यप्रवरे तु वेगाश्चत्वार इष्टावमने षडष्टौ। जघन्यमध्यप्रवरे तु वेगाश्चत्वार इष्टावमने षडष्टौ। दशैव ते द्वित्रिगुणा विरेके प्रस्थस्तथा स्याद्विचतुर्गुणश्च। दशैव ते द्वित्रिगुणा विरेके प्रस्थस्तथा स्याद्विचतुर्गुणश्च। जघन्यमध्यप्रवरे तु वेगाश्चत्वार इष्टावमने षडष्टौ। दशैव ते द्वित्रिगुणा विरेके प्रस्थस्तथा स्याद्विचतुर्गुणश्च। जघन्यमध्यप्रवरे तु वेगाश्चत्वार इष्टावमने षडष्टौ। दशैव ते द्वित्रिगुणा विरेके प्रस्थस्तथा स्याद्विचतुर्गुणश्च। पित्तावसानं वमनं विरेकात्। पित्तावसानं वमनं विरेकात्। अर्धं कफान्तं च विरेकमाहुः। अर्धं कफान्तं च विरेकमाहुः। द्वित्रान् च विट्कानपनीय वेगान्। द्वित्रान् च विट्कानपनीय वेगान्। मेयं विरेके वमने तु पीतम्। मेयं विरेके वमने तु पीतम्। पित्तावसानं वमनं विरेकादर्धं कफान्तं च विरेकमाहुः। पित्तावसानं वमनं विरेकादर्धं कफान्तं च विरेकमाहुः। द्वित्रान् च विट्कानपनीय वेगान् मेयं विरेके वमने तु पीतम्। द्वित्रान् च विट्कानपनीय वेगान् मेयं विरेके वमने तु पीतम्। पित्तावसानं वमनं विरेकादर्धं कफान्तं च विरेकमाहुः। द्वित्रान् च विट्कानपनीय वेगान् मेयं विरेके वमने तु पीतम्। पित्तावसानं वमनं विरेकादर्धं कफान्तं च विरेकमाहुः। द्वित्रान् च विट्कानपनीय वेगान् मेयं विरेके वमने तु पीतम्। अथैनं वामितं भूयः। अथैनं वामितं भूयः। स्नेहस्वेदोपपादितम्। स्नेहस्वेदोपपादितम्। श्लेष्मकाले गते ज्ञात्वा। श्लेष्मकाले गते ज्ञात्वा। कोष्ठं सम्यग् विरेचयेत्। कोष्ठं सम्यग् विरेचयेत्। अथैनं वामितं भूयः स्नेहस्वेदोपपादितम्। अथैनं वामितं भूयः स्नेहस्वेदोपपादितम्। श्लेष्मकाले गते ज्ञात्वा कोष्ठं सम्यग् विरेचयेत्। श्लेष्मकाले गते ज्ञात्वा कोष्ठं सम्यग् विरेचयेत्। अथैनं वामितं भूयः स्नेहस्वेदोपपादितम्। श्लेष्मकाले गते ज्ञात्वा कोष्ठं सम्यग् विरेचयेत्। अथैनं वामितं भूय स्नेहस्वेदोपपादितम्। श्लेष्मकाले गते ज्ञात्वा कोष्ठं सम्यग् विरेचयेत्। बहुपित्तो मृदुः कोष्ठः। बहुपित्तो मृदुः कोष्ठः। क्षीरेणापि विरिच्यते। क्षीरेणापि विरिच्यते। प्रभूतमारुतः क्रूरः। प्रभूतमारुतः क्रूरः। कृच्छ्राच्छामादिकैरपि। कृच्छ्राच्छामादिकैरपि। बहुपित्तो मृदुः कोष्ठः क्षीरेणापि विरिच्यते। बहुपित्तो मृदुः कोष्ठः क्षीरेणापि विरिच्यते। प्रभूतमारुतः क्रूरः कृच्छ्राच्छामादिकैरपि। प्रभूतमारुतः क्रूरः कृच्छ्राच्छामादिकैरपि। बहुपित्तो मृदुः कोष्ठः क्षीरेणापि विरिच्यते। प्रभूतमारुतः क्रूरः कृच्छ्राच्छामादिकैरपि। बहुपित्तो मृदुः कोष्ठः क्षीरेणापि विरिच्यते। प्रभूतमारुतः क्रूरः कृच्छ्राच्छामादिकैरपि। कषायमधुरैः पित्ते। कषायमधुरैः पित्ते। विरेकः कटुकैः कफे। विरेकः कटुकैः कफे। स्निग्धोष्णलवणैर्वायौ। स्निग्धोष्णलवणैर्वायौ। अप्रवृत्तौ तु पाययेत्। अप्रवृत्तौ तु पाययेत्। कषायमधुरैः पित्ते विरेकः कटुकैः कफे। कषायमधुरैः पित्ते विरेकः कटुकैः कफे। स्निग्धोष्णलवणैर्वायावप्रवृत्तौ तु पाययेत्। स्निग्धोष्णलवणैर्वायावप्रवृत्तौ तु पाययेत्। कषायमधुरैः पित्ते विरेकः कटुकैः कफे। स्निग्धोष्णलवणैर्वायावप्रवृत्तौ तु पाययेत्। कषायमधुरैः पित्ते विरेकः कटुकैः कफे। स्निग्धोष्णलवणैर्वायावप्रवृत्तौ तु पाययेत्। उष्णाम्बुस्वेदयेदस्य। उष्णाम्बुस्वेदयेदस्य। पाणितापेन चोदरम्। पाणितापेन चोदरम्। उत्थानेऽल्पे दिने तस्मिन्। उत्थानेऽल्पे दिने तस्मिन्। भुक्त्वान्येद्युः पुनः पिबेत्। भुक्त्वान्येद्युः पुनः पिबेत्। उष्णाम्बुस्वेदयेदस्य पाणितापेन चोदरम्। उष्णाम्बुस्वेदयेदस्य पाणितापेन चोदरम्। उत्थानेऽल्पे दिने तस्मिन् भुक्त्वान्येद्युः पुनः पिबेत्। उत्थानेऽल्पे दिने तस्मिन् भुक्त्वान्येद्युः पुनः पिबेत्। उष्णाम्बुस्वेदयेदस्य पाणितापेन चोदरम्। उत्थानेऽल्पे दिने तस्मिन् भुक्त्वान्येद्युः पुनः पिबेत्। उष्णाम्बुस्वेदयेदस्य पाणितापेन चोदरम्। उत्थानेऽल्पे दिने तस्मिन् भुक्त्वान्येद्युः पुनः पिबेत्। अदृढस्नेहकोष्ठस्तु। अदृढस्नेहकोष्ठस्तु। पिबेदूर्ध्वं दशाहतः। पिबेदूर्ध्वं दशाहतः। भूयोऽप्युपस्कृततनुः। भूयोऽप्युपस्कृततनुः। स्नेहस्वेदैर्विरेचनम्। स्नेहस्वेदैर्विरेचनम्। अदृढस्नेहकोष्ठस्तु पिबेदूर्ध्वं दशाहतः। अदृढस्नेहकोष्ठस्तु पिबेदूर्ध्वं दशाहतः। भूयोऽप्युपस्कृततनुः स्नेहस्वेदैर्विरेचनम्। भूयोऽप्युपस्कृततनुः स्नेहस्वेदैर्विरेचनम्। अदृढस्नेहकोष्ठस्तु पिबेदूर्ध्वं दशाहतः। भूयोऽप्युपस्कृततनुः स्नेहस्वेदैर्विरेचनम्। अदृढस्नेहकोष्ठस्तु पिबेदूर्ध्वं दशाहतः। भूयोऽप्युपस्कृततनुः स्नेहस्वेदैर्विरेचनम्। यौगिकं सम्यगालोच्य। यौगिकं सम्यगालोच्य। स्मरन् पूर्वमतिक्रमम्। स्मरन् पूर्वमतिक्रमम्। यौगिकं सम्यगालोच्य स्मरन् पूर्वमतिक्रमम्। यौगिकं सम्यगालोच्य स्मरन् पूर्वमतिक्रमम्। हृत्कुक्ष्यशुद्धिररुचिः। हृत्कुक्ष्यशुद्धिररुचिः। उत्क्लेशश्लेष्मपित्तयोः। उत्क्लेशश्लेष्मपित्तयोः। कण्डूविदाहः पिटिकाः। कण्डूविदाहः पिटिकाः। पीनसो वातविग्रहः। पीनसो वातविग्रहः। हृत्कुक्ष्यशुद्धिररुचिरुत्क्लेशश्लेष्मपित्तयोः। हृत्कुक्ष्यशुद्धिररुचिरुत्क्लेशश्लेष्मपित्तयोः। कण्डूविदाहः पिटिकाः पीनसो वातविग्रहः। कण्डूविदाहः पिटिकाः पीनसो वातविग्रहः। हृत्कुक्ष्यशुद्धिररुचिरुत्क्लेशश्लेष्मपित्तयोः। कण्डूविदाहः पिटिकाः पीनसो वातविग्रहः। हृत्कुक्ष्यशुद्धिररुचिरुत्क्लेशश्लेष्मपित्तयोः। कण्डूविदाहः पिटिका पीनसो वातविग्रहः। अयोगलक्षणं योगः। अयोगलक्षणं योगः। वैपरीत्ये यथोदितात्। वैपरीत्ये यथोदितात्। विट्पित्तकफवातेषु। विट्पित्तकफवातेषु। निःसृतेषु क्रमाच्रवेत्। निःसृतेषु क्रमाच्रवेत्। अयोगलक्षणं योगो वैपरीत्ये यथोदितात्। अयोगलक्षणं योगो वैपरीत्ये यथोदितात्। विट्पित्तकफवातेषु निःसृतेषु क्रमाच्रवेत्। विट्पित्तकफवातेषु निःसृतेषु क्रमाच्रवेत्। अयोगलक्षणं योगो वैपरीत्ये यथोदितात्। विट्पित्तकफवातेषु निःसृतेषु क्रमाच्रवेत्। अयोगलक्षणं योगो वैपरीत्ये यथोदितात्। विट्पित्तकफवातेषु निःसृतेषु क्रमाच्रवेत्। निःश्लेष्मपित्तमुदकम्। निःश्लेष्मपित्तमुदकम्। श्वेतं कृष्णं सलोहितम्। श्वेतं कृष्णं सलोहितम्। मांसधावनतुल्यं वा। मांसधावनतुल्यं वा। मेदः खण्डाभमेव वा। मेदः खण्डाभमेव वा। निःश्लेष्मपित्तमुदकं श्वेतं कृष्णं सलोहितम्। निःश्लेष्मपित्तमुदकं श्वेतं कृष्णं सलोहितम्। मांसधावनतुल्यं वा मेदः खण्डाभमेव वा। मांसधावनतुल्यं वा मेदः खण्डाभमेव वा। निःश्लेष्मपित्तमुदकं श्वेतं कृष्णं सलोहितम्। मांसधावनतुल्यं वा मेदः खण्डाभमेव वा। निःश्लेष्मपित्तमुदकं श्वेतं कृष्णं सलोहितम्। मांसधावनतुल्यं वा मेदः खण्डाभमेव वा। गुदनिःसरणं तृष्णा। गुदनिःसरणं तृष्णा। भ्रमो नेत्रप्रवेशनम्। भ्रमो नेत्रप्रवेशनम्। भवन्त्यतिविरिक्तस्य। भवन्त्यतिविरिक्तस्य। तथातिवमनामयाः। तथातिवमनामयाः। गुदनिःसरणं तृष्णा भ्रमो नेत्रप्रवेशनम्। गुदनिःसरणं तृष्णा भ्रमो नेत्रप्रवेशनम्। भवन्त्यतिविरिक्तस्य तथातिवमनामयाः। भवन्त्यतिविरिक्तस्य तथातिवमनामयाः। गुदनिःसरणं तृष्णा भ्रमो नेत्रप्रवेशनम्। भवन्त्यतिविरिक्तस्य तथातिवमनामयाः। गुदनिःसरणं तृष्णा भ्रमो नेत्रप्रवेशनम्। भवन्त्यतिविरिक्तस्य तथातिवमनामयाः। सम्यग्विरिक्तमेनं च। सम्यग्विरिक्तमेनं च। वमनोक्तेन योजयेत्। वमनोक्तेन योजयेत्। धूमवर्ज्येन विधिना। धूमवर्ज्येन विधिना। ततो वमितवानिव। ततो वमितवानिव। सम्यग्विरिक्तमेनं च वमनोक्तेन योजयेत्। सम्यग्विरिक्तमेनं च वमनोक्तेन योजयेत्। धूमवर्ज्येन विधिना ततो वमितवानिव। धूमवर्ज्येन विधिना ततो वमितवानिव। सम्यग्विरिक्तमेनं च वमनोक्तेन योजयेत्। धूमवर्ज्येन विधिना ततो वमितवानिव। सम्यग्विरिक्तमेनं च वमनोक्तेन योजयेत्। धूमवर्ज्येन विधिना ततो वमितवानिव। क्रमेणान्नानि भुञ्जानः। क्रमेणान्नानि भुञ्जानः। भजेत् प्रकृतिभोजनम्। भजेत् प्रकृतिभोजनम्। मन्दवह्निमसंशुद्धम्। मन्दवह्निमसंशुद्धम्। अक्षामं दोषदुर्बलम्। अक्षामं दोषदुर्बलम्। क्रमेणान्नानि भुञ्जानो भजेत् प्रकृतिभोजनम्। क्रमेणान्नानि भुञ्जानो भजेत् प्रकृतिभोजनम्। मन्दवह्निमसंशुद्धमक्षामं दोषदुर्बलम्। मन्दवह्निमसंशुद्धमक्षामं दोषदुर्बलम्। क्रमेणान्नानि भुञ्जानो भजेत् प्रकृतिभोजनम्। मन्दवह्निमसंशुद्धमक्षामं दोषदुर्बलम्। क्रमेणान्नानि भुञ्जानो भजेत् प्रकृतिभोजनम्। मन्दवह्निमसंशुद्धमक्षामं दोषदुर्बलम्। अदृष्टजीर्णलिङ्गं च। अदृष्टजीर्णलिङ्गं च। लङ्घयेत् पीतभेषजम्। लङ्घयेत् पीतभेषजम्। स्नेहस्वेदौषधोत्क्लेश। स्नेहस्वेदौषधोत्क्लेश। सङ्गैरिति न बाध्यते। सङ्गैरिति न बाध्यते। अदृष्टजीर्णलिङ्गं च लङ्घयेत् पीतभेषजम्। अदृष्टजीर्णलिङ्गं च लङ्घयेत् पीतभेषजम्। स्नेहस्वेदौषधोत्क्लेशसङ्गैरिति न बाध्यते। स्नेहस्वेदौषधोत्क्लेशसङ्गैरिति न बाध्यते। अदृष्टजीर्णलिङ्गं च लङ्घयेत् पीतभेषजम्। स्नेहस्वेदौषधोत्क्लेशसङ्गैरिति न बाध्यते। अदृष्टजीर्णलिङ्गं च लङ्घयेत् पीतभेषजम्। स्नेहस्वेदौषधोत्क्लेशसङ्गैरिति न बाध्यते। संशोधनास्रविस्राव। संशोधनास्रविस्राव। स्नेहयोजनलङ्घनैः। स्नेहयोजनलङ्घनैः। यात्यग्निर्मन्दतां तस्मात्। यात्यग्निर्मन्दतां तस्मात्। क्रमं पेयादिमाचरेत्। क्रमं पेयादिमाचरेत्। संशोधनास्रविस्रावस्नेहयोजनलङ्घनैः। संशोधनास्रविस्रावस्नेहयोजनलङ्घनैः। यात्यग्निर्मन्दतां तस्मात् क्रमं पेयादिमाचरेत्। यात्यग्निर्मन्दतां तस्मात् क्रमं पेयादिमाचरेत्। संशोधनास्रविस्रावस्नेहयोजनलङ्घनैः। यात्यग्निर्मन्दतां तस्मात् क्रमं पेयादिमाचरेत्। संशोधनास्रविस्रावस्नेहयोजनलङ्घनैः। यात्यग्निर्मन्दतां तस्मात् क्रमं पेयादिमाचरेत्। श्रुताल्पपित्तश्लेष्माणं। श्रुताल्पपित्तश्लेष्माणं। मद्यपं वातपैत्तिकं। मद्यपं वातपैत्तिकं। पेयां न पाययेत्तेषां। पेयां न पाययेत्तेषां। तर्पणादिक्रमो हितः। तर्पणादिक्रमो हितः। श्रुताल्पपित्तश्लेष्माणं मद्यपं वातपैत्तिकं। श्रुताल्पपित्तश्लेष्माणं मद्यपं वातपैत्तिकं। पेयां न पाययेत्तेषां तर्पणादिक्रमो हितः। पेयां न पाययेत्तेषां तर्पणादिक्रमो हितः। श्रुताल्पपित्तश्लेष्माणं मद्यपं वातपैत्तिकम्। पेयां न पाययेत्तेषां तर्पणादिक्रमोहितः। श्रुताल्पपित्तश्लेष्माणं मद्यपं वातपैत्तिकम्। पेयां न पाययेत्तेषां तर्पणादिक्रमोहितः। अपक्वं वमनं दोषान्। अपक्वं वमनं दोषान्। पच्यमानं विरेचनम्। पच्यमानं विरेचनम्। निर्हरेद्वमनस्यातः। निर्हरेद्वमनस्यातः। पाकं न प्रतिपालयेत्। पाकं न प्रतिपालयेत्। अपक्वं वमनं दोषान् पच्यमानं विरेचनम्। अपक्वं वमनं दोषान् पच्यमानं विरेचनम्। निर्हरेद्वमनस्यातः पाकं न प्रतिपालयेत्। निर्हरेद्वमनस्यातः पाकं न प्रतिपालयेत्। अपक्वं वमनं दोषान् पच्यमानं विरेचनम्। निर्हरेद्वमनस्यातः पाकं न प्रतिपालयेत्। अपक्वं वमनं दोषान् पच्यमानं विरेचनम्। निर्हरेद्वमनस्यातः पाकं न प्रतिपालयेत्। दुर्बलो बहुदोषश्च। दुर्बलो बहुदोषश्च। दोषपाकेन यः स्वयम्। दोषपाकेन यः स्वयम्। दुर्बलो बहुदोषश्च। दोषपाकेन यः स्वयम्। दुर्बलो बहुदोषश्च। दोषपाकेन यः स्वयम्। विरिच्यते भेदनीयैः। विरिच्यते भेदनीयैः। भोज्यैस्तमुपपादयेत्। भोज्यैस्तमुपपादयेत्। दुर्बलशोधितः पूर्वम्। दुर्बलशोधितः पूर्वम्। अल्पदोषः कृशो नरः। अल्पदोषः कृशो नरः। विरिच्यते भेदनीयैर्भोज्यैस्तमुपपादयेत्। विरिच्यते भेदनीयैर्भोज्यैस्तमुपपादयेत्। दुर्बलशोधितः पूर्वमल्पदोषः कृशो नरः। दुर्बलशोधितः पूर्वमल्पदोषः कृशो नरः। विरिच्यते भेदनीयैर्भोज्यैस्तमुपपादयेत्। दुर्बलशोधितः पूर्वमल्पदोषः कृशो नरः। विरिच्यते भेदनीयैर्भोज्यैस्तमुपपादयेत्। दुर्बलशोधितः पूर्वमल्पदोषः कृशो नरः। अपरिज्ञातकोष्ठश्च। अपरिज्ञातकोष्ठश्च। पिबेन्मृद्वल्पमौषधम्। पिबेन्मृद्वल्पमौषधम्। वरं तदसकृत्पीतम्। वरं तदसकृत्पीतम्। अन्यथा संशयावहम्। अन्यथा संशयावहम्। अपरिज्ञातकोष्ठश्च पिबेन्मृद्वल्पमौषधम्। अपरिज्ञातकोष्ठश्च पिबेन्मृद्वल्पमौषधम्। वरं तदसकृत्पीतमन्यथा संशयावहम्। वरं तदसकृत्पीतमन्यथा संशयावहम्। अपरिज्ञातकोष्ठश्च पिबेन्मृद्वल्पमौषधम्। वरं तदसकृत्पीतमन्यथा संशयावहम्। अपरिज्ञातकोष्ठश्च पिबेन्मृद्वल्पमौषधम्। वरं तदसकृत्पीतमन्यथा संशयावहम्। हरेद्बहूंश्चलान् दोषान्। हरेद्बहूंश्चलान् दोषान्। अल्पानल्पान् पुनः पुनः। अल्पानल्पान् पुनः पुनः। दुर्बलस्य मृदुद्रव्यैः। दुर्बलस्य मृदुद्रव्यैः। अल्पान् संशमयेत्तु तान्। अल्पान् संशमयेत्तु तान्। हरेद्बहूंश्चलान् दोषान् अल्पानल्पान् पुनः पुनः। हरेद्बहूंश्चलान् दोषान् अल्पानल्पान् पुनः पुनः। दुर्बलस्य मृदुद्रव्यैरल्पान् संशमयेत्तु तान्। दुर्बलस्य मृदुद्रव्यैरल्पान् संशमयेत्तु तान्। हरेद्बहूंश्चलान् दोषान् अल्पानल्पान् पुनः पुनः। दुर्बलस्य मृदुद्रव्यैरल्पान् संशमयेत्तु तान्। हरेद्बहूंश्चलान् दोषानल्पानल्पान् पुनः पुनः। दुर्बलस्य मृदुद्रव्यैरल्पान् संशमयेत्तु तान्। क्लेशयन्ति चिरं ते हि। क्लेशयन्ति चिरं ते हि। हन्योर्वैनमनिर्हृताः। हन्योर्वैनमनिर्हृताः। मन्दाग्निं क्रूरकोष्ठं च। मन्दाग्निं क्रूरकोष्ठं च। सक्षारलवणैर्घृतैः। सक्षारलवणैर्घृतैः। क्लेशयन्ति चिरं ते हि। हन्योर्वैनमनिर्हृताः। क्लेशयन्ति चिरं ते हि। हन्योर्वैनमनिर्हृताः। मन्दाग्निं क्रूरकोष्ठं च। सक्षारलवणैर्घृतैः। मन्दाग्निं क्रूरकोष्ठं च। सक्षारलवणैर्घृतैः। क्लेशयन्ति चिरं ते हि। हन्योर्वैनमनिर्हृताः। मन्दाग्निं क्रूरकोष्ठं च। सक्षारलवणैर्घृतैः। क्लेशयन्ति चिरं ते हि। हन्योर्वैनमनिर्हृताः। मन्दाग्निं क्रूरकोष्ठं च। सक्षारलवणैर्घृतैः। सन्धुक्षिताग्निं विजित। सन्धुक्षिताग्निं विजित। कफवातं च शोधयेत्। कफवातं च शोधयेत्। रूक्षबह्वनिलक्रूर। रूक्षबह्वनिलक्रूर। कोष्ठव्यायामशीलिनाम्। कोष्ठव्यायामशीलिनाम्। सन्धुक्षिताग्निं विजितकफवातं च शोधयेत्। सन्धुक्षिताग्निं विजितकफवातं च शोधयेत्। रूक्षबह्वनिलक्रूरकोष्ठव्यायामशीलिनाम्। रूक्षबह्वनिलक्रूरकोष्ठव्यायामशीलिनाम्। सन्धुक्षिताग्निं विजितकफवातं च शोधयेत्। रूक्षबह्वनिलक्रूरकोष्ठव्यायामशीलिनाम्। सन्धुक्षिताग्निं विजितकफवातं च शोधयेत्। रूक्षबह्वनिलक्रूरकोष्ठव्यायामशीलिनाम्। दीप्ताग्नीनां च भैषज्यम्। दीप्ताग्नीनां च भैषज्यम्। अविरेच्यैव जीर्यति। अविरेच्यैव जीर्यति। तेभ्यो बस्तिं पुरा दद्यात्। तेभ्यो बस्तिं पुरा दद्यात्। ततः स्निग्धं विरेचनम्। ततः स्निग्धं विरेचनम्। दीप्ताग्नीनां च भैषज्यमविरेच्यैव जीर्यति। दीप्ताग्नीनां च भैषज्यमविरेच्यैव जीर्यति। तेभ्यो बस्तिं पुरा दद्यात्। ततः स्निग्धं विरेचनम्। तेभ्यो बस्तिं पुरा दद्यात्। ततः स्निग्धं विरेचनम्। दीप्ताग्नीनां च भैषज्यमविरेच्यैव जीर्यति। तेभ्यो बस्तिं पुरा दद्यात्। ततः स्निग्धं विरेचनम्। दीप्ताग्नीनां च भैषज्यमविरेच्यैव जीर्यति। तेभ्यो बस्तिं पुरा दद्यात्। ततः स्निग्धं विरेचनम्। शक्रन्निर्हृत्य वा किञ्चित्। शक्रन्निर्हृत्य वा किञ्चित्। तीक्ष्णाभिः फलवर्तिभिः। तीक्ष्णाभिः फलवर्तिभिः। प्रवृत्तं हिमलं स्निग्धः। प्रवृत्तं हिमलं स्निग्धः। विरेको निर्हरेत् सुखम्। विरेको निर्हरेत् सुखम्। शक्रन्निर्हृत्य वा किञ्चित् तीक्ष्णाभिः फलवर्तिभिः। शक्रन्निर्हृत्य वा किञ्चित् तीक्ष्णाभिः फलवर्तिभिः। प्रवृत्तं हिमलं स्निग्धो विरेको निर्हरेत् सुखम्। प्रवृत्तं हिमलं स्निग्धो विरेको निर्हरेत् सुखम्। शक्रन्निर्हृत्य वा किञ्चित् तीक्ष्णाभिः फलवर्तिभिः। प्रवृत्तं हिमलं स्निग्धो विरेको निर्हरेत् सुखम्। शक्रन्निर्हृत्य वा किञ्चित् तीक्ष्णाभिः फलवर्तिभिः। प्रवृत्तं हिमलं स्निग्धो विरेको निर्हरेत् सुखम्। विषाभिघातपिटिका। विषाभिघातपिटिका। कुष्ठशोफविसर्पिणः। कुष्ठशोफविसर्पिणः। कामला पाण्डुमेहार्तान्। कामला पाण्डुमेहार्तान्। नातिस्निग्धान् विशोधयेत्। नातिस्निग्धान् विशोधयेत्। विषाभिघातपिटिका कुष्ठशोफविसर्पिणः। विषाभिघातपिटिका कुष्ठशोफविसर्पिणः। कामला पाण्डुमेहार्तान् नातिस्निग्धान् विशोधयेत्। कामला पाण्डुमेहार्तान् नातिस्निग्धान् विशोधयेत्। विषाभिघातपिटिका कुष्ठशोफविसर्पिणः। कामला पाण्डुमेहार्तान् नातिस्निग्धान् विशोधयेत्। विषाभिघातपिटिका कुष्ठशोफविसर्पिणः। कामला पाण्डुमेहार्तान् नातिस्निग्धान् विशोधयेत्। सर्वान् स्नेहविरेकैश्च। सर्वान् स्नेहविरेकैश्च। रूक्षैस्तु स्नेहभावितान्। रूक्षैस्तु स्नेहभावितान्। कर्मणां वमनादीनां। कर्मणां वमनादीनां। पुनरप्यन्तरेन्तरे। पुनरप्यन्तरेन्तरे। सर्वान् स्नेहविरेकैश्च रूक्षैस्तु स्नेहभावितान्। सर्वान् स्नेहविरेकैश्च रूक्षैस्तु स्नेहभावितान्। कर्मणां वमनादीनां पुनरप्यन्तरेन्तरे। कर्मणां वमनादीनां पुनरप्यन्तरेन्तरे। सर्वान् स्नेहविरेकैश्च रूक्षैस्तु स्नेहभावितान्। कर्मणां वमनादीनां पुनरप्यन्तरेन्तरे। सर्वान् स्नेहविरेकैश्च रूक्षैस्तु स्नेहभावितान्। कर्मणां वमनादीनां पुनरप्यन्तरेन्तरे। स्नेहस्वेदौ प्रयुञ्जीत। स्नेहस्वेदौ प्रयुञ्जीत। स्नेहमन्ते बलाय च। स्नेहमन्ते बलाय च। मलो हि देहादुत्क्लेश्य। मलो हि देहादुत्क्लेश्य। ह्रियते वाससो यथा। क्रियते वाससो यथा। स्नेहस्वेदौ प्रयुञ्जीत। स्नेहमन्ते बलाय च। स्नेहस्वेदौ प्रयुञ्जीत। स्नेहमन्ते बलाय च। मलो हि देहादुत्क्लेश्य। क्रियते वाससो यथा। मलो हि देहादुत्क्लेश्य। क्रियते वाससो यथा। स्नेहस्वेदौ प्रयुञ्जीत। स्नेहमन्ते बलाय च। मलो हि देहादुत्क्लेश्य। क्रियते वाससो यथा। स्नेहस्वेदौ प्रयुञ्जीत। स्नेहमन्ते बलाय च। मलो हि देहादुत्क्लेश्य। क्रियते वाससो यथा। स्नेहस्वेदैस्तथोत्क्लिष्टः। स्नेहस्वेदैस्तथोत्क्लिष्टः। शोध्यते शोधनैर्मलः। शोध्यते शोधनैर्मलः। स्नेहस्वेदावनभ्यस्य। स्नेहस्वेदावनभ्यस्य। कुर्यात् संशोधनं तु यः। कुर्यात् संशोधनं तु यः। स्नेहस्वेदैस्तथोत्क्लिष्टः शोध्यते शोधनैर्मलः। स्नेहस्वेदैस्तथोत्क्लिष्टः शोध्यते शोधनैर्मलः। स्नेहस्वेदावनभ्यस्य कुर्यात् संशोधनं तु यः। स्नेहस्वेदावनभ्यस्य कुर्यात् संशोधनं तु यः। स्नेहस्वेदैस्तथोत्क्लिष्टः शोध्यते शोधनैर्मलः। स्नेहस्वेदावनभ्यस्य कुर्यात् संशोधनं तु यः। स्नेहस्वेदैस्तथोत्क्लिष्टः शोध्यते शोधनैर्मलः। स्नेहस्वेदावनभ्यस्य कुर्यात् संशोधनं तु यः। दारुशुष्कमिवानामे। दारुशुष्कमिवानामे। शरीरं तस्य दीर्यते। शरीरं तस्य दीर्यते। दारुशुष्कमिवानामे। शरीरं तस्य दीर्यते। दारुशुष्कमिवानामे। शरीरं तस्य दीर्यते। बुद्धिप्रसादं बलमिन्द्रियाणां। बुद्धिप्रसादं बलमिन्द्रियाणां। धातुस्थिरत्वं ज्वलनस्य दीप्तिम्। धातुस्थिरत्वं ज्वलनस्य दीप्तिं चिराच्च पाकं वयसः करोति। चिराच्च पाकं वयसः करोति। संशोधनं सम्यगुपास्यमानम्। संशोधनं सम्यगुपास्यमानम्। बुद्धिप्रसादं बलमिन्द्रियाणां धातुस्थिरत्वं ज्वलनस्य दीप्तिम्। बुद्धिप्रसादं बलमिन्द्रियाणां धातुस्थिरत्वं ज्वलनस्य दीप्तिम्। चिराच्च पाकं वयसः करोति। संशोधनं सम्यगुपास्यमानम्। चिराच्च पाकं वयसः करोति। संशोधनं सम्यगुपास्यमानम्। बुद्धिप्रसादं बलमिन्द्रियाणां धातुस्थिरत्वं ज्वलनस्य दीप्तिम्। चिराच्च पाकं वयसः करोति। संशोधनं सम्यगुपास्यमानम्। बुद्धिप्रसादं बलमिन्द्रियाणां धातुस्थिरत्वं ज्वलनस्य दीप्तिम्। चिराच्च पाकं वयसः करोति। संशोधनं सम्यगुपास्यमानम्। इति श्रीवैद्यपतिसिंहगुप्तसूनुश्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने वमनविरेचनविधिर्नामाष्टादशोऽध्यायः।